भगवते वासुदेवाया श्रीमन्नारायणीयं दशकम् ओन्पत् ब्रह्माविण्डे भगवद्दर्शनं स्थितः सकमलोद्भवस्तवहिनाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रदिदिशं विवृ नना चतुर्वदनतामकाद् विकसदष्टदृष्ट्यम्बुजां महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायोह्यहं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौठति तदीयमतिमोहनं न तु दृष्टवान् ततः सकलनालिकाविवरमार्ग मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्त्यकमलोदरे सुखनिषण्ण एकाग्रथीः समाधिबलमादथे भवदनुग्रह शतेन परिवर् सरै दृढसमाधिबन्धोल्लसत् पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हिरूपमन्तर्दृशा व्यचष्टपरितुष्ट धिर्भुजगोगभोगाश्रयं किरीटमकुटोलसत् कटकहारकेयूरयुङ् मणिस्फुरितमेखलं पीताम्बरं। कलाय कुसुमप्रभं गळतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्दा श्रुति करदर्शितप्रचुरवैभवश्रीपते हरे जय जय प्रभो पदमुपैषिदिष्ट्यादृशोः कुरुष्वधियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिण वर्णित स्वगुणबंहि मा पाहि मां रचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयोविधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटे द्युदीर्यगिरमादथा मुदितचेतसं वेधसं शतं कृततपास्ततः स खलु दिव्यसंवत्सराम् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष किलकम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भित पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सा प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वरा त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्द